ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अध सप्तमोऽध्यायः। मैत्रेय उवाच इत्यजेनानुनीतेन भवेन परितुष्यताम् अभ्यधायि महाबाहो प्रहस्य श्रूयतामिति। श्रीमहादेव उवाच नाकं प्रजेश बालानां वर्णयेनानुचिन्तये देवमायाभिभूतानां दण्डस्तत्र धृतो मया प्रजापतेर्दग्धशीर्ष्णो भवत्वजमुखं शिरकां मित्रस्य चक्षुषे भागं स्वं बर्हिषो भगकां पूषा तु यजमानस्य दद्भिर्जक्षतु पिष्ठभुक् देवा प्रकृत सर्वाङ्गा ये मत् उच्छेषणं ददुः बाहुभ्यामश्विनो पुष्णो हस्ताभ्यां कृतबाहवकां भवन्द्वध्वर्यवश्चान्ये भस्तश्मश्रुभ्यगुर्भवेत्। मैत्रेय उवाच तदा सर्वाणि भूतानि श्रुत्वा मीढुष्टमोदितं परितुष्टात्मभिस्ताद साधुः साध्वित्यधा ब्रुवन् तदो मीढ्वां समामन्त्र्य शुनासीरा सहर्षिभिः भूयस्तदेव यजनं समीढस्द्वेदसो ययुः विधाय कार्ष्णन्येन च तद्यदाह भगवान् भवः समददुःखस्य कायेन सवनीयः पशोशिरः सन्धीयमाने शिरसि दक्षो रुद्राभिभीक्षितः सद्यः सुप्त इवोत्तस्थौ ददृशे चाग्रतो मृटम् तदा वृषध्वजद्वेष कलिलात्मा प्रजापतिः शिवावलोकादभवच्चद्रद्रद्दद इवामलः भवस्तवाय कृदधीर्नाशक्नोदनुरागतः औत्कण्ठ्यात् बाष्पकलया सम्भरेतां सुतां स्मरन् कृच्छ्रात् संस्तभ्य च मनः प्रेममिह्वलिदः सुधीः शशंस निर्व्यलीकेन भावेनेशं प्रजापतिः दक्ष उवाच भूयाननुग्रहः हतो भवता कृतो मे दण्डस्त्वया मयि धृतो यदविप्रलब्धः न ब्रह्मबन्धुषु च वां भगवन्नवज्ञा तुभ्यं हरेश्च कुत एव धृतव्रतेषु विद्यादप्रोव्रतद्धरान्मुखदस्म विप्रान् ब्रह्म आत्मतत्त्वम् अवितुं प्रथमं त्वमस्क्रात् तद्ब्रह्माणनं परम सर्वविपस्तुपासि पालः पशूनिव विभो प्रगृहीतदण्डः य असौ माया विदितत्वतत्त्वदृशा सभायां क्षिप्तो दुरुक्तिविशिखैरगणय्य तन्माम् अर्वाक्पतन्दमर्कतमन्निन्दयापात् दृष्टा आर्द्रया स भगवान् स्वकृतेन तुष्येत्। मैत्रेय उवाच क्षमाप्यवं समीढ्वंसं ब्रह्मणा चानुमन्त्रितकां कर्म सन्धानयामास सोपाध्यार्त्यत्तत्तिगादिभिः वैष्णवं यज्ञसन्दत्य त्रिकपालं द्विजोतमाकां पुरोडाशं निरवपन् वीरसंसर्गशुद्धये अध्वर्युण्ण अत्तः स्विषा यजमानो विशापदे धिया विशुद्धया दध्यौ तथा प्रादुरबुद्धरिः तदा स्वप्रभया तेषां द्योतयन्त्यादिशो दशां मुष्णांस्तेज उपानीद तार्क्षेण स्तोत्रवाजिनां श्यामो हिरण्यरशना अर्ककिरीटजुष्टा नीलाळकभ्रमरमण्डितकुण्डलास्यकां कम्बुचक्रशरच्चापगदासि चर्म व्यग्रैर्हिरण्मयभुजैरिव कर्णिकारकां वक्षस्य दिश्रितवधूर्वनमाल्यद्वार हासावलोककलया रमयंश्च विश्वं पार्श्वब्रह्मद्विजनमचामरराजहंसः श्वेतादपत्रशशिनोपरि राज्यमानः तमुपागतमालक्ष्य सर्वे सुरगणादयः प्रणेमुस्सहतोत्थाय ब्रह्मेन्द्रत्यक्षनायगाः तद्देजसा हदरुज सन्नजिह्वाससाध्वसाः मूर्ध्ना धृताञ्जलिपुडा उपदस्तुरदोक्षजम्
अभ्यर्वाग्यर्तया यस्य महित्वात्मभुवादयः यदामधिगृह्णन्ति स्म कृतानुग्रहविग्रहं दक्षो गृहीतार्हणसाधनोत्तमं यज्ञेश्वरं विश्वसृजां परं गुरुं सुनन्दनन्दनान्यद्गुरुगैर्वृतं मुदा गृणन् प्रपेते प्रयतकृताञ्जलिः दक्ष उवाच शुद्धं स्वधान्युपरदाखिल बुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिषिध्य मायां तिष्ठस्तं यैव पुरुषत्वपेत्य तस्य आस्ते भवान् परिशुद्ध इवान्मतन्द्रः ऋत्विज ऊचुः तत्त्वं न ते वयनमज्ञञ्जनरुद्रशापात् कर्मण्यवग्रहदिदो भगवन्मदामः धर्मोपलक्षणमिदं त्रिवृतद्वरकाख्यं ज्ञातं यदर्थमधिदैव मदोऽव्यवस्थाः सदस्या ऊचुः उल्पद्यध्वन्यशरण उरुक्लेशदुर्ग अन्धकोग्र व्याळानिष्टे विषयमृततृष्णात्मगो गेहोरुबारक द्वन्द्वश्वब्रेकलमृगभये शोगदाव अग्नसार्थक पादौ कस्ते शरणदकदायादिकामोपसृष्टक रुद्र उवाच तव वरदवराङ्क्रावशिषेहा किलार्थः हेऽपि मुनिभिरसक्तैरादनेर्हार्हरीये यदि रचितधियं मा विद्यलोक अपवधं जपति न गणये तत्त्वत्परानुग्रहेण भृगुरुवाच यन्मायया गहनयापकृतात्मबोधा ब्रह्मादयस्तनुवृतस्तमसि स्वपन्तक नात्मन् श्रितं तव विदन्त्यधुनापि तत्त्वं स अयं प्रसीदतु भवान् प्रणतात्मबन्धुः ब्रह्मोवाच नैतत्स्वरूपं भवद असौ पदार्थ भेदग्रहै पुरुषायावधीक्षेत् ज्ञानस्य चार्थस्य गुणस्य चाश्रयो मायामयाद्यतिरिक्तो यदस्त्वम् इन्द्र उवाच इदमप्यच्युत विश्वभावनं वपुरानन्दकरं मनोदृशां सुरविद्विष्टपणैरुदायुधैर्भुजदण्डैरुपवन्नमष्टभिः पत्न्य ऊचुः यज्ञ अयं तव यजनायकेन सृष्टो विध्वस्तपशुपदिनाद्यदक्षकोपात् तं नस्त्वं शवशयनाभशान्तमेधं यज्ञात्मनलिनरुजादृशा पुनीः ऋषय ऊचुः अनन्वितं ते भगवन् विचेष्टितं यदात्मना चरसि हि कर्मणाज्यसे विभूतये यद उपसेदुरीश्वरीं न मन्यते स्वयनमनुवर्ततिं भवान् सिद्धा ऊचुः अयं त्वत्कथामृषपीयूषनद्यां मनोवारणक्लेशदावाग्निदग्धः त्रिशार्थ अवगाढो न सस्मार भावदावं न नष्टक्रामदि ब्रह्मसम्बन्नवन्नः यजमान्यर्वाचः स्वागतं तप्रसीदेश तुभ्यं नमः श्रीनिवास श्रियाकान्तयात्राहिनः त्वामृत अधीशनाङ्गैर्मगशोभदे शीर्कनीककबन्धो यदा पुरुषः लोकपाला ऊचुः दृष्ट किं नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन दृश्यं मायाहेशे भवदीया हि भूमन् यस्त्वं षष्टपञ्चभिर्भासि भूतैः योगेश्वरा ऊचुः प्रेयान्नते अन्यो अस्त्यमुदस्त्वयि प्रभो विश्वात्मनिरे निक्षेण पृथग्य आत्मनः अधाभिभक्त्येष दयोपधावदा अनन्यवृत्त्यानुगृहेण वत्सला जगद्भुतवस्थितिलेषु दैवतो बहुभिद्यमानगुणय आत्ममायया रचितात्मभेदमतये स्वसंस्थया विनिर्वर्तितब्रह्मगुणात्मने नमः ब्रह्मोवाच नमस्ते श्रितसत्त्वाय धर्मादीनं च सूतये निर्गुणाय च यत्काष्ठं नाकं वेदापरे अपि यज्ञिरुवाच यत्तेजकासं सुसमिद्धतेजा हव्यं वके स्वध्वर आज्यसिक्तं तं यज्ञियं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणत अस्मि यज्ञम् देवा ऊचुः पुरा कल्पापाये स्वकृतं मुदिरीकृत्य विकृतं त्वामेव्यादस्मिन् सलिल उरगेन्द्रादिशयने पुमान् शेषे सिद्ध्यैर्हृदि विमृश्यतात्यात्मपदभिः स एवाद्याक्षणोऽद्यपदि चरसि भूत्यानवसिन्नः
गन्धर्वा ऊचुः अंशाशास्ते देवमरिच्यादय एते ब्रह्मेन्द्रान्त्या देवगणा रुद्रपुरोगाः क्रीडाभाण्डं विश्वमिदं यस्य विभूमन् तस्मै नित्यं नाद नमस्ते करवाम। विद्याधरा ऊजुः त्वन्माययार्थमभिपद्य कळेबर अस्मिन् कृत्वा ममाहमिति दुर्मदिरुत्पदैः स्वैः क्षिप्ता अप्यसद्विषया लालय आत्ममोहं युष्मत्कथामृतनिषेवग उद्युदस्येत् ब्राह्मणा ऊचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशय स्वयं त्वं हमन्द्रः समिधर्भपात्राणि च त्वं सद्यस्य द्विजो दम्पती देवता अग्निहोत्रं स्वदा सोम आज्यं पशुः त्वं पुरागां रसाय महासूकरो दंश्रया पद्मिनी वारणेन्द्रो यथा स्तूयमानो ननन्दिलीलया योगिभिर्व्यूजहर्तत्रयी गात्र यज्ञक्रतुः सप्रसीदत्वमस्कारमाक्षाङ्किशदां दर्शनं ते परिभ्रष्टसत्कर्मणां कीर्त्यमाने नृभृनात्मयज्ञे च ते यज्ञविघ्नाक्षयं यान्ति तस्मै नमः। मैत्रेय उवाच इति दक्षकविर्यज्ञं भद्र रुद्रावमर्षितं कीर्त्यमाने ऋषिकेशे संनिन्ये यज्ञभावने भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभाष आभाष्य प्रीयमाण इवानघ। श्रीभगवानुवाच अहं ब्रह्मा च सर्वच्च जगदकारणं परम् आत्मेश्वर उपद्रष्टा स्वयं दृगवशिषेणः आत्ममायां समाविश्य स अहं गुणमयीं द्विज सृजन् रक्षन् हरन् विश्वं दद्रे सज्ञां क्रियोचिताम् तस्मिन् ब्रह्मण्यद्वितीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि भेदेनाज्ञ अनुपश्यति यदा पुमान स्वाङ्गेषु शिरवाण्यादिक्षु क्वचित् पारक्य बुद्धिं कुरुते एवं भूतेषु मत्परकां त्रयाणामेकभावानां यो न पश्यति वैभिदां सर्वभूतात्मनां ब्रह्मन् स शान्तिमधिगच्छति। मैत्रेय उवाच एवं भगवता अधिष्ठः प्रजापतिपतिर्हरिम् अर्चित्वा कृतनु स्वेन देवानुभयद अजयत् रुद्रं च स्वेन भागेन ह्युपादावत्समामोहितः कर्मणो दवसानेन सोमपानि ददापनिभिः उदवस्य सर्हत्विग्गिभिः सस्नाव बभृतं ततः तस्मा अप्यनुभावेन स्वेनैवावाप्तदादसे धर्म एव मदिं दत्त्वा त्रिदशास्ते दिवं ययुः एवं दाक्षायणी हित्वा सदी पूर्वकळेबरं जज्ञे हिमवदक्षेत्रे मेनायामिति शुश्रुमां तमेव दयिदं भूय आवृङ्क्ते पदिमम्बिकाम् अनन्यभावे गगतिं शक्तिः गुप्तेव परिपूरुषम् एतल्भगवतः शुभां शम्भोः कर्मदक्षाद्वरद्रुकः श्रुतं भागवताचिष्याद् दुद्धवान् मे बृहस्पतेः इदं पवित्रं परमीशचेष्टितं यशस्यमायुष्यमखौर्कमर्षणं यो नित्यदा अकर्ण्य नर अनुकीर्तयेद् दुन्योक्यदं कौरव भक्तिभावदक इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धः दक्षयज्ञसंधानं नाम सप्तमा अध्यायः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरु भगवन् नमस्ते।